శ్రీమాత్రే నమః. మోక పంచశతి 5వ శతకం మందస్మిత శతకంలోని 31వ శ్లోకం నుండి 40వ శ్లోకం వరకు. చేతశ్రీతలయంతు నః పశుపతేః ఆనందజీవాతవో నమ్రాణాం నయనాధ్వసీమసు శరచ్చంద్రాతపోపక్రమాః సంసారాఖ్యసరోరుహాకరఖలీ कारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्घोषणचातुरीमिव तिरः कर्तुं परिष्कुर्वते कुर्युन्नः कुलशैलराजतनये कूलङ्कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्त्यान्तरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्वकर्मकुहना चोरेण मारागमा व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षिस्मितकन्दलेन कलुषा स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैषाकरः श्रीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिब्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमहः सम्पर्कतप्तं मिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्बत्वन्मृदुलस्मितामृतरसे मन्त्वा विधूय व्यधाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्त अनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथेषु धाशीतलः कामाक्षि प्रथमान विभ्रम विधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यन्द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितम् स्मेरं कारयति स्म ताण्डव विनोदा आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुक्तिर्द्रष्टुमशक्यमेव मनसा मूढस्य मे चक्षुषो मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैषाकरं मण्डलम्
हंसैरेव शरद्विलाससमये व्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बम् दिवः पुण्यैरेव मृदुस्मितैस्तव मुखम् पुष्णाति शोभाभरम्।